सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कश्चन राजा उत्तमं प्रशासनं तस्य राज्ये प्रजाः सुखेन आसन्। तथापि राज्ञः असन्तोषः। मम राज्ये स्थितानां विविधपूजापद्धतीनां मध्ये ऐकमत्यं नास्ति। एकस्य देवस्य पूजकः अन्यं देवं निन्दति। विविधदेवभक्ताः परस्परं निन्दन्तः कालं यापयन्ति इति। अतः सः कदाचित् विविधमतानां प्रमुखाणां मेलनम् आयोजितवान्। तत्र तेन उक्तं, मम राज्ये सर्वे एकस्याः एव पूजापद्धतेः अनुसरणं कुर्युः इति मम अपेक्षा। या पूजापद्धतिः श्रेष्ठा सा एव देशस्थैः सर्वैः अनुस्रीयेत। तस्मात् भवन्तः सर्वे समालोच्य श्रेष्ठां पूजापद्धतिं चिन्वन्तु। यदि विद्यमानेषु पूजापद्धतिषु कापि श्रेष्ठा न स्यात् तर्हि सर्वतः गुणान् गृहीत्य नूतनायाः पूजापद्धतेः एव स्वरूपं निश्चेतुम् अपि अर्हन्ति भवन्तः इति। विविधमतीयाः विद्वांसाः बहुधा चर्चां कृतवन्तः। तथापि का पूजापद्धतिः श्रेष्ठा इति निर्णेतुं न शक्तं तैः। सर्वसम्मतायाः पूजापद्धतेः निर्माणे अपि ते समर्थाः न जाताः। अथ कदाचित् कश्चन महात्मा तं देशम् आगतवान्। राज्ञः चिन्तनं तेन ज्ञातं। सः राजप्रासादं गत्वा धान्यागारं गतवान् राज्ञा सह। धान्यागारे बहुविधानि धान्यानि आसन्। तानि दृष्ट्वा महात्मा अपृच्छत्, अनेकप्रकाराणि धान्यानि किमर्थं सन्ति अत्र? अनेकप्रकारकाणि धान्यानि वर्धयन्ति, अतः मम धान्यागारे अपि अनेकविधानि धान्यानि सन्ति, राजा अवदत्। महात्मना पृष्टं, जनाः किमर्थम् अनेकविधानि धान्यानि वर्धयन्ति? किमर्थम् एकविधम् एव धान्यं तैः न वर्ध्यते इति। प्रदेशभेदात् रुचिभेदः भवति। वातावरणभेदात् आवश्यकतासु अपि भेदः भवति। अन्यच्च शरीरपोषणाय विविधानां धान्यानाम् आवश्यकता भवति। तस्मात् जनाः विविधानि धान्यानि वर्धयन्ति। सर्वत्र अपि एकस्यैव धान्यस्य वर्धनं न युक्तं। तत् जनाः अपि न सहन्ते। आरोग्यदृष्ट्या अपि तत् उचितं न, राज्ञा उक्तम्। यथा धान्ये वैविध्यम् अपेक्ष्यते तथैव पूजापद्धत्यादिषु अपि वैविध्यम् अपेक्ष्यते एव। समग्रे देशे एका एव पूजापद्धतिः भवितुं न अर्हति। जनानां रुचयः, आसक्तयः, प्रीतयः च भवन्ति विभिन्नाः। तदनुगुणं पूजापद्धतिं चिन्वन्ति ते। अतः पूजापद्धतिषु वैविध्यं गुणाय एव इति बोधितवान् महात्मा।